जय श्री राम। रामचंद्राय जनकराजदामनोहराय मामकाभीष्टदाय महितमङ्गलम्। रामचंद्राय जनकराजदामनोहराय मामकाभीष्टदाय महितमङ्गलम्। कोसलेशाय मन्दहासदासपोषणाय वासवादिविनुतसद्वरदमङ्गलम्। चारुकुङ्कुमोपेतचन्दन विचर्चिताय हारकटकशोभिताय भूरिमङ्गलम्। ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलदसदृशदेहाय चारुमङ्गलम्। देवकी पुत्राय देवदेवोत्तमाय चापजातगुरुवराय भव्यमङ्गलम्। देवकी पुत्राय देवदेवोत्तमाय चापजातगुरुवराय भव्यमङ्गलम्। पुण्डरीकाक्षाय पूर्णचन्द्रवदनाय अण्डजातवाहनाय अतुलमङ्गलम्। विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्तकामिताय सुभगमङ्गलम्। रामदास मृदुलहृदय तामरस निवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम्। रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलम्। महितमङ्गलम् महितमङ्गलम्। जय श्री राम।